श्रीमहामृत्युञ्जय ध्यान हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्यतोऽयं शिरः सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत् पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकम् चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहं सूर्येन्दग्निविलोचनं करतले पाशाक्षसूत्राङ्कुशां भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति यद्वाशात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम् ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दुप्रगलतसुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति
स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्यो भयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम् वाण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु देवोऽयं सर्वदेवाद्यः सूरीरुन्मत्तवत्सितः बाहुबलीवर्धकोऽस्य याञ्जकस्येष्टदः सतु नन्दिस्कन्धाधिरूढोऽपि त्रिप्रद्मित्यतिगः स्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोष्टमूर्तिः स भूतवन्दिस्तुतो जितः रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचर्क्षराट् द्रष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्दद चित्ते मे समन्तात् परिपालय हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्य तोयं शिरः सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत् पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकं चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहं सूर्येन्द्वग्निविलोचनं करतले पाशाक्षसूत्राङ्कुशां भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति यद्वा शात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पदमासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिमवसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम्
ओम अस्य श्री महामृत्युंजय स्तोत्र मंत्रस्य श्री मार्कंडेय ऋषिः अनुष्टुभ छंदः श्री मृत्युंजयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शांत्यर्थम सकलैश्वर्य प्राप्त्यर्थम जपे विनियोगः। चंद्रार्काग्नि विलोचनम स्मित मुखम पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्ष सत्र विलसत पाणिं हिमांशुप्रभं कोटीन्दु प्रगलत सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ओं रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्यो भयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम् वाण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु। देवोऽयं सर्वदेवाद्यः सूरीरुन्मत्तवत्सितः बाहुबलीवर्धकोऽस्य याञ्जकस्येष्टदः सतु। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः स्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं। सद्यो जातोऽष्टमूर्तिः स भूतवन्द्यस्तुतो जितः रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां। स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रासुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव। कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव।
श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचर्क्षराट् द्रष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्दद चित्ते मे समन्तात् परिपालय हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्यतोऽयं शिरः सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत् पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकम् चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहम् सूर्येन्द्वग्निविलोचनं करतले पाशाक्षसोत्राङ्कुशां भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति यद्वा स्यात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम् ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्-छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः चन्द्रार्काग्निविलोचनमस्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसतपाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम् वाण्या अन्त उक्तोऽस्य नान्यथा। सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु। देवोऽयं सर्वदेवाद्यः सूरीरुन्मत्तवत्सितः। बाहुबलीवर्धकोऽस्य याञ्जकस्येष्टदः सतु। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः स्वभूः। दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं। सद्यो जातोऽष्टमूर्तिः स भूतवन्द्यस्तुतोजितः। रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां। स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते। तीव्रा सुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव। कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः। तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव। श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः। रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचक्षराट्। द्रष्टा वसति सर्वत्र बत मामीक्षसे न किम्। स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते। तिष्ठानन्दद चित्ते मे समन्तात् परिपालय। हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्यतोऽयं शिरः। सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ। अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत्। पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकं। चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद। हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहं। सूर्येन्द्वग्निविलोचनं करतले पाशाक्षसूत्राङ्कुशां। भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे। स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं। व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति। यद्वा स्यात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते। त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं। रतनाकल्पोज्ज्वलाङ्गं परशुमृगवरा
भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिमवसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम्। ओम अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्-छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम्। वाण्यांकाररूपिण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु। देवोऽयं सर्वदेवाद्यः सूरीरुन्मत्तवत्सितः बाहुबलीवर्धकोऽस्य याञ्जकस्येष्टदः सतु। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः स्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं। सद्यो जातोष्टमूर्तिः स भूतवन्द्यस्तुतो जितः
रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचर्क्षराट् द्रष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्दद चित्ते मे समन्तात् परिपालय हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्य तोयं शिरः सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत् पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकं चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहं सूर्येन्द्वग्निविलोचनं करतले पाशाक्षसूत्राङ्कुशां भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति यद्वाशात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पदमासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिमवसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम् ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः चन्द्रार्काग्निविलोचनमस्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसतपाणिं हिमांशुप्रभं कोटीन्दुप्रगलतसुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगताम् नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम् वाण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु देवोऽयं सर्वदेवाद्यः सूरीरुन्मत्तवत्सितः बाहुबलीवर्धकोऽस्य याञ्जकस्येष्टदः सतु नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः स्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोष्टमूर्तिः स भूतवन्द्यस्तुतो जितः रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रासुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचक्षराट् द्रष्टावसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्दद चित्ते मे समन्तात् परिपालय हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्यतोऽयं शिरः सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत् पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकं चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहं सूर्येन्द्वग्निविलोचनं करतले पाशाक्षसूत्राङ्कुशां भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति यद्वा स्यात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम्। ओम अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनमस्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसतपाणिं हिमांशुप्रभं कोटीन्दुप्रगलत्सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम्। वाण्या अन्त उक्तोऽस्य नान्यथा सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु। देवोऽयं सर्वदेवाद्यः सूरीरुन्मत्तवत्सितः
वाहोबलीवर्दकोऽस्य याञ्जकस्येष्टदः सतु नन्दिस्कन्धादिरूढोऽपि त्रिप्रमित्यतिगः स्वभूः दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं सद्यो जातोष्टमूर्तिः स भूतवन्द्यस्तुतोजितः रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते तीव्रा सुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचर्क्षराट् द्रष्टा वसति सर्वत्र बत मामीक्षसे न किं स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते तिष्ठानन्दद चित्ते मे समन्तात् परिपालय हस्ताम्भोजयुगस्थकुम्भयुगलादुद्धृत्य शिरः सिञ्चन्तं करयोर्युगेन दधतं स्वाङ्के सकुम्भौ करौ अक्षस्त्रगमृगहस्तमम्बुजगतं मूर्धस्थचन्द्रं स्रवत् पीयूषोत्रतनुं भजे सगिरिजं मृत्युञ्जयं त्र्यम्बकं चन्द्रोद्भासितमूर्धजं सुरपतिं पीयूषपात्रं वहद हस्ताब्जेन दधत सुदिव्यममलं हास्याय पङ्केरुहं सूर्येन्द्वग्निविलोचनं करतले पाशाक्षसोत्राङ्कुशां भोजं बिभ्रतमक्षयं पशुपतिं मृत्युञ्जयं संस्मरे स्मर्तव्याखिललोकवर्ति सततं यज्जङ्गमस्थावरं व्याप्तं येन च यत् प्रपञ्चविहितं मुक्तिश्च यत् सिद्ध्यति यद्वाशात् प्रणवत्रिभेदगहनं श्रुत्वा च यद्गीयते त्वदवस्तुस्थितिसिद्धयेस्तु वरदं ज्योतिस्त्रयोत्थं महः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं श्रीमहामृत्युञ्जयस्तोत्रम् ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप्छन्दः श्रीमृत्युञ्जयो देवता गौरीशक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्षसत्रविलसतपाणिं हिमांशुप्रभं कोटीन्दुप्रगलतसुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत् ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं
नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धूलित सर्वांगम नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहारकर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिव सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः। तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहारुद्रस्तोत्रम् वाण्या अन्त उक्तोऽस्य नान्यथा। सुरस्त्रिभुवनेशः स नः सर्वान्तस्थितोऽवतु। देवोऽयं सर्वदेवाद्यः सूरिरुन्मत्तवत्सितः। बाहुबलीवर्धकोऽस्य याञ्जकस्येष्टदः सतु। नन्दिस्कन्धाधिरूढोऽपि त्रिप्रमित्यतिगः स्वभूः। दशायस्य न शम्भुं तं सन्तं वन्देऽखिलात्मकं। सद्यो जातोऽष्टमूर्तिः स भूतवन्दिस्तुतोजितः। रक्ष्यमनमथहन्नाथ तोकधर्माणमध्यमां। स्वतो हेतोर्जगद्धेतो दयानाथाम्बिकापते। तीव्रा सुहृत्त्रिविधहृत्तापान् मृत्योश्च मामव। कृतागसमपि यात्रत्रे मृत्योस्त्वं च भिषक्तमः। तत्सिन्धिं भिन्धि सर्वाक योनिर्मुञ्जस्व मां शिव। श्रीदपुष्टिदते व्याप्तं दिक्षु क्षीरनिभं यशः। रुङ्मार्ष्टिकृद्रक्ष्यमां त्वं गङ्गायनमूर्तिचर्क्षराट्। द्रष्टा वसति सर्वत्र बत मामीक्षसे न किम्। स्तुतेर्धर्मेश शक्तिर्निरस्तमृत्यो न मेजते। तिष्ठानन्दद चित्ते मे समन्तात् परिपालय।